अथ नवमोऽध्यायः। सूत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्मविवित्सयात् ततो विनशनं प्रागात् यत्र देवव्रतोपतत् तदा ते भ्रातरः सर्वे सदश्वैः स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्र व्यासधौम्यादयस्तथा भगवानपि विप्रर्षे रथेन सदनञ्जयः सतैर्व्यरोचत नृपः कुबेरैव गुह्यकैः दृष्ट्वा निपतितं भूमौ दिवश्च्युतमिवामरम् प्रणेमुः पाण्डवाभीष्मम् सानुगाः सहचक्रिणात् तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तमा राजर्षयश्च तत्रासन् द्रष्टुम् भरतपुङ्गवम् पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदश्वो भरद्वाजः सशिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमदः त्रितो गृत्समदोसितः कक्षीवान् गौतमोत्रिश्च कौशिकोतसुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यैरुपेता जग्मुः कश्यपाङ्गिरसादयः तान् समेतान् महाभागान्
उपलभ्य वसूत्तमः उपलभ्य वसूत्तमः उपलभ्य वसूत्तमः पूजयामास धर्मज्ञो पूजयामास धर्मज्ञो पूजयामास धर्मज्ञो देशकालविभागवित् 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 कृष्णं च तत्प्रभावज्ञ कृष्णं च तत्प्रभावज्ञ कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरम् आसीनं जगदीश्वरम् आसीनं जगदीश्वरम् हृदिस्थं पूजयामास हृदिस्थं पूजयामास हृदिस्थं पूजयामास माययोपात्तविग्रहम् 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 पाण्डुपुत्रानुपासीनान् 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 प्रश्रय प्रेमसङ्गतान् प्रश्रय प्रेमसङ्गतान् प्रश्रय प्रेमसङ्गतान् अभ्याचष्टानुरागाश्रैः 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 अन्धीभूतेन चक्षुषा अन्धीभूतेन चक्षुषा अन्धीभूतेन चक्षुषा अहो कष्टम् अहोन्याय्यम् अहो कष्टम् अहोन्याय्यम् अहो कष्टम् अहोन्याय्यम् यद्यूयम् धर्मनन्दनाः यद्यूयम् धर्मनन्दनाः यद्यूयम् धर्मनन्दनाः जीवितुम् नार्हत क्लिष्टम् जीवितुम् नार्हत क्लिष्टम् जीवितुम् नार्हत क्लिष्टम् विप्रधर्माच्युताश्रयाः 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 संस्थिते अथिरते पाण्डौ संस्थिते अथिरते पाण्डौ संस्थिते अथिरते पाण्डौ पृता बालप्रजावधूः पृता बालप्रजावधूः पृता बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् युष्मत्कृते बहून् क्लेशान् युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवती मुहुः प्राप्ता तोकवती मुहुः प्राप्ता तोकवती मुहुः सर्वं कालकृतं मन्ये सर्वं कालकृतं मन्ये सर्वं कालकृतं मन्ये भवतां च यदप्रियम् भवतां च यदप्रियम् भवतां च यदप्रियम् सपालो यद्वशे लोको सपालो यद्वशे लोको सपालो यद्वशे लोको वायोरिव गणावलिः वायोरिव गणावलिः वायोरिव गणावलिः यत्र धर्मसुतो राजा यत्र धर्मसुतो राजा यत्र धर्मसुतो राजा कदा पाणिर्वृकोदरः कदा पाणिर्वृकोदरः कदा पाणिर्वृकोदरः कृष्णोऽस्त्रीगाण्डिवं चापम् कृष्णोऽस्त्रीगाण्डिवं चापम् कृष्णोऽस्त्रीगाण्डिवं चापम् सुहृत्कृष्णस्ततो विपत् सुहृत्कृष्णस्ततो विपत् सुहृत्कृष्णस्ततो विपत् न ह्यस्य करिहि चिद्राजन् न ह्यस्य करिहि चिद्राजन् न ह्यस्य करिहि चिद्राजन् पुमान् वेद विधित्सितम् पुमान् वेद विधित्सितम् पुमान् वेद विधित्सितम् यद्विजिज्ञासया युक्ता यद्विजिज्ञासया युक्ता यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोऽपि मुह्यन्ति कवयोऽपि मुह्यन्ति कवयोऽपि तस्मादिदं दैवतन्त्रम् तस्मादिदं दैवतन्त्रम् तस्मादिदं दैवतन्त्रम् व्यवस्य भरतर्षभा व्यवस्य भरतर्षभा व्यवस्य भरतर्षभा तस्यानुविहितो नाथ तस्यानुविहितो नाथ
तस्यानुविहितो नाथ नाथ पाहि प्रजाः प्रभो नाथ पाहि प्रजाः प्रभो नाथ पाहि प्रजाः प्रभो एष वै भगवान् साक्षात् एष वै भगवान् साक्षात् एष वै भगवान् साक्षात् आद्यो नारायणः पुमान् आद्यो नारायणः पुमान् आद्यो नारायणः पुमान् मोहयन् मायया लोकम् मोहयन् मायया लोकम् मोहयन् मायया लोकम् गूढः चरति वृष्णिषु गूढः चरति वृष्णिषु गूढः चरति वृष्णिषु अस्यानुभावम् भगवान् अस्यानुभावम् भगवान् अस्यानुभावम् भगवान् वेदगुह्यतमम् शिवः वेदगुह्यतमम् शिवः वेदगुह्यतमम् शिवः देवर्षिः नारदः साक्षात् देवर्षिः नारदः साक्षात् देवर्षिः नारदः साक्षात् भगवान् कपिलो नृप भगवान् कपिलो नृप भगवान् कपिलो नृप यम् मन्यसे मातुलेयम् यम् मन्यसे मातुलेयम् यम् मन्यसे मातुलेयम् प्रियम् मित्रम् सुहृत्तमम् प्रियम् मित्रम् सुहृत्तमम् प्रियम् मित्रम् सुहृत्तमम् अकरोः सचिवम् दूतम् अकरोः सचिवम् दूतम् अकरोः सचिवम् दूतम् सौहृदादत सारथिम् सौहृदादत सारथिम् सौहृदादत सारथिम् सर्वात्मनः समदृशो सर्वात्मनः समदृशो सर्वात्मनः समदृशो ह्यद्वयस्यानहङ्कृतेः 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 तत्कृतम् अतिवैषम्यम् तत्कृतम् अतिवैषम्यम् तत्कृतम् अतिवैषम्यम् निरवद्यस्य न क्वचित् निरवद्यस्य न क्वचित् निरवद्यस्य न क्वचित् तथाप्येकान्तभक्तेषु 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 पश्य भूपानुकम्पितम् पश्य भूपानुकम्पितम् पश्य भूपानुकम्पितम् यन्मे सूंस्त्यजतः साक्षात् यन्मे सूंस्त्यजतः साक्षात् यन्मे सूंस्त्यजतः साक्षात् कृष्णो दर्शनमागतः कृष्णो दर्शनमागतः कृष्णो दर्शनमागतः भक्त्यावेश्य मनो यस्मिन् भक्त्यावेश्य मनो यस्मिन् भक्त्यावेश्य मनो यस्मिन् वाचा यन्नाम कीर्तयन् वाचा यन्नाम कीर्तयन् वाचा यन्नाम कीर्तयन् त्यजन् कलेवरम् योगी त्यजन् कलेवरम् योगी त्यजन् कलेवरम् योगी मुच्यते कामकर्मभिः मुच्यते कामकर्मभिः मुच्यते कामकर्मभिः स देवदेवो भगवान् प्रतीक्षताम् स देवदेवो भगवान् प्रतीक्षताम् स देवदेवो भगवान् प्रतीक्षताम् कळेवरम् यावदिदम् हिनोम्यहम् कळेवरम् यावदिदम् हिनोम्यहम् कळेवरम् यावदिदम् हिनोम्यहम् प्रसन्नः सारुणलोचनोल्लसत् प्रसन्नः सारुणलोचनोल्लसत् प्रसन्नः सारुणलोचनोल्लसत् मुकाम्बुजो ध्यानपतश्चतुर्भुजः मुकाम्बुजो ध्यानपतश्चतुर्भुजः मुकाम्बुजो ध्यानपतश्चतुर्भुजः सूत उवाच सूत उवाच सूत उवाच युधिष्ठिरस्तदाकर्ण्य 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 शयानम् शरपञ्जरे शयानम् शरपञ्जरे शयानम् शरपञ्जरे
अपृच्छत् विविधान् धर्मान् अपृच्छत् विविधान् धर्मान् अपृच्छत् विविधान् धर्मान् ऋषीणां चानुशृण्वताम् ऋषीणां चानुशृण्वताम् ऋषीणां चानुशृण्वताम् पुरुषस्वभावविहितान् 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 यथा वर्णं यथाश्रमम् यथा वर्णं यथाश्रमम् यथा वर्णं यथाश्रमम् वैराग्यरागोपादिभ्याम् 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 आम्नादोभयलक्षणान् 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 दानधर्मान् राजधर्मान् दानधर्मान् राजधर्मान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः मोक्षधर्मान् विभागशः मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् स्त्रीधर्मान् भगवद्धर्मान् स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः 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 धर्मार्थकाममोक्षांश्च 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 सहोपायान् यथा मुने सहोपायान् यथा मुने सहोपायान् यथा मुने नानाख्यानेतिहासेषु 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 वर्णयामास तत्त्ववित् वर्णयामास तत्त्ववित् वर्णयामास तत्त्ववित् धर्मं प्रवदतस्तस्य धर्मं प्रवदतस्तस्य धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थितः सकालः प्रत्युपस्थितः सकालः प्रत्युपस्थितः यो योगिनश्छन्दमृत्योः यो योगिनश्छन्दमृत्योः यो योगिनश्छन्दमृत्योः वाञ्छितस्तु उत्तरायणः वाञ्छितस्तु उत्तरायणः वाञ्छितस्तु उत्तरायणः तदोपसंहृत्य गिरः सहस्रणीः तदोपसंहृत्य गिरः सहस्रणीः तदोपसंहृत्य गिरः सहस्रणीः विमुक्तसङ्गम् मन आदिपूरुषे विमुक्तसङ्गम् मन आदिपूरुषे विमुक्तसङ्गम् मन आदिपूरुषे कृष्णे लसत्पीतपटे चतुर्भुजे कृष्णे लसत्पीतपटे चतुर्भुजे कृष्णे लसत्पीतपटे चतुर्भुजे पुरस्थिते अमीलितदृग्व्यधारयत् पुरस्थिते अमीलितदृग्व्यधारयत् पुरस्थिते अमीलितदृग्व्यधारयत् विशुद्धया धारणया हताशुभः विशुद्धया धारणया हताशुभः विशुद्धया धारणया हताशुभः तदीक्षयैवाशु गतायुधव्यतः तदीक्षयैवाशु गतायुधव्यतः तदीक्षयैवाशु गतायुधव्यतः निवृत्तसर्वेन्द्रियवृत्तिविभ्रमः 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 तुष्टावजन्यम् विसृजन् जनार्दनम् तुष्टावजन्यम् विसृजन् जनार्दनम् तुष्टावजन्यम् विसृजन् जनार्दनम् श्रीभीष्म उवाच श्रीभीष्म उवाच श्रीभीष्म उवाच इति मतिरुपकल्पिता वितृष्णा इति मतिरुपकल्पिता वितृष्णा इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूम्नि भगवति सात्वतपुङ्गवे विभूम्नि भगवति सात्वतपुङ्गवे विभूम्नि स्वसुखमुपगते क्वचिद् विहर्तुम्
स्वसुखमुपगते क्वचिद् विहर्तुम् प्रकृतिमुपेयुषी यद्भवप्रवाहः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जम् विजयसखे रतिरस्तु मे नवद्या युधितुरगरजो विधूम्रविश्वक् कचलुलितश्रमवार्यलङ्कृतास्ये मम निशितशरैः विभिद्यमान त्वचि विलसत्कवचेस्तु कृष्णात्मा सपदि सखिवचो निशम्य मध्ये निजपरयोर्बलयोरथं निवेश्य स्थितवती परसैनिकायुः अक्ष्णाकृतवती पार्थसखे रतिर्ममास्तु व्यवहितपृथनामुकं निरीक्ष्य स्वजनवधाद्विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया यः चरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञाम् ऋतमधिकर्तुम् अवप्लुतो रतस्तः धृतरथचरणोऽभ्ययाच्छलद्गुः हरिरिव हन्तुमिभम् गतोत्तरीयः शितविशिकहतो विशीर्णदंशः
क्षतज परिप्लुत आततायिनो मे क्षतज परिप्लुत आततायिनो मे क्षतज परिप्लुत आततायिनो मे प्रसभम् अभिससार मद्वधार्तम् प्रसभम् अभिससार मद्वधार्तम् प्रसभम् अभिससार मद्वधार्तम् स भवतु मे भगवान् गतिर्मुकुन्दः स भवतु मे भगवान् गतिर्मुकुन्दः स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्बात्ततोत्रे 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 धृतहयरश्मिनी तच्छ्रिये क्षणीये धृतहयरश्मिनी तच्छ्रिये क्षणीये धृतहयरश्मिनी तच्छ्रिये क्षणीये भगवतिरतिरस्तु मे मुमूर्षोः भगवतिरतिरस्तु मे मुमूर्षोः भगवतिरतिरस्तु मे मुमूर्षोः यमिह निरीक्ष्य हतागता स्वरूपम् यमिह निरीक्ष्य हतागता स्वरूपम् यमिह निरीक्ष्य हतागता स्वरूपम् ललितगतिविलास वल्गुहास ललितगतिविलास वल्गुहास ललितगतिविलास वल्गुहास प्रणयनिरीक्षणकल्पितोरुमानाः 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 कृतमनुकृतवत्यमुन्मदान्ताः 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 प्रकृतिमगन् किल यस्य गोपवद्वः प्रकृतिमगन् किल यस्य गोपवद्वः प्रकृतिमगन् किल यस्य गोपवद्वः मुनिगणनृपवर्यसङ्कुले अन्तः सदसि मुनिगणनृपवर्यसङ्कुले अन्तः सदसि मुनिगणनृपवर्यसङ्कुले अन्तः सदसि युधिष्ठिरराजसूय येषाम् युधिष्ठिरराजसूय येषाम् युधिष्ठिरराजसूय येषाम् अर्हणम् उपवेदईक्षणीयो अर्हणम् उपवेदईक्षणीयो अर्हणम् उपवेदईक्षणीयो मम दृशिगोचर एषा विरात्मा मम दृशिगोचर एषा विरात्मा मम दृशिगोचर एषा विरात्मा तमिममहमजम् शरीरभाजाम् तमिममहमजम् शरीरभाजाम् तमिममहमजम् शरीरभाजाम् हृदि हृदि दिष्टितम् आत्मकल्पितानाम् हृदि हृदि दिष्टितम् आत्मकल्पितानाम् हृदि हृदि दिष्टितम् आत्मकल्पितानाम् प्रतिदृशमिव नैकधार्कमेकम् प्रतिदृशमिव नैकधार्कमेकम् प्रतिदृशमिव नैकधार्कमेकम् समधिगतोऽस्मि विदूतभेदमोहः समधिगतोऽस्मि विदूतभेदमोहः समधिगतोऽस्मि विदूतभेदमोहः सूत उवाच सूत उवाच सूत उवाच कृष्णे एवं भगवति कृष्णे एवं भगवति कृष्णे एवं भगवति मनोवाग्दृष्टिवृत्तिभिः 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 आत्मन्यात्मानमावेश्य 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 सोऽन्तश्वास उपारमत् सोऽन्तश्वास उपारमत्
सोऽन्तश्वास उपारमत् सम्पद्यमानमाज्ञाय भीष्मम् ब्रह्मणि निष्करे सर्वे बभूवुस्ते तूष्णीम् वयांसीव दिनात्यये तत्र दुन्दुभयो नेदुः देवमानववादिताः शशंसुः साधवो राज्ञाम् खात्पेतुः पुष्पवृष्टयः तस्य निर्हरणादीनि सम्परेतस्य भार्गवा युधिष्ठिरः कारयित्वा मुहूर्तम् दुःखितोऽभवत् तुष्टुवुर्मुनयो हृष्टाः कृष्णम् तद्गुह्यनामभिः ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रययुः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयम् पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा च अनुमतो राजा वासुदेवानुमोदितः चकार राज्यम् धर्मेण पितृपैतामहं विभुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नवमोऽध्यायः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द सद्गुरुनाथ महाराज की जय।